श्रीमते रामानुजाय नमः। अथ पंचमोऽध्यायः। सूत उवाच अथन्तं सुखमासीन उपासीनं बृहश्रवाः देवर्षिप्राह विप्रशिं वीणापानिस्मयन्यव। अथन्तं सुखमासीन उपासीनं बृहश्रवाः देवर्षिप्राह विप्रशिं वीणापानिस्मयन्यव। नारदो उवाच पाराशर्य महाभागभवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नमपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं। जिज्ञासितमधीतं च यद्ब्रह्म यत्तत्सनातनं तथापि शोचयस्यात्मानम् अकृतार्थ इव प्रभो। व्यास उवाच अस्य मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तगादबोधं पृच्छामहे त्वात्मभवात्मभूतं। स वै भवान् वेद समस्तगुह्यमुपासितो यत्पुरुषः पुराणः परावरेषु मनसैव विश्वं सृजत्यवत्यति गुणैरसङ्गः। त्वं पर्यटनर्कैव त्रिलोकीम् अन्तश्चरो वायुर्वात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनम् अलं विचक्ष्व। श्रीनारद उवाच भवतानुदितप्रायमिषो भगवतो मलं येनैवासो न तुष्येत मन्ये तद्दर्शनमखिलं। यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः। तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामानिनन्दसे शोङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नैष्कर्म्यप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। अतो महाभाग भवान् अमोघदृक् शुचिश्रवासि सत्यरतो धृतव्रतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितं। ततोऽन्यथा किञ्चन यद्विवक्षितः पृथग्दृशस्तत्कृतरूपनामभिः न कर्हिचित् क्वापि च दुःस्थितामतिर्लभेदवाताहतनौरिवास्पदम्। जुगुप्सितं धर्मकृतेऽनुशासितः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतीतरस्थितो न मन्यते तस्य निवारणं जनः। विचक्षणोऽस्यार्हति वेदितं विभो अनन्तपारस्य निवृत्तितः सुखं प्रवर्तमानस्य गुणैरनात्मनः ततो भवान् दर्शयच्चेष्टितं विभोः। त्यक्त्वा सुधर्मं चरणाम्बुजं हरेः भजन्नपक्वोऽथ पतेत ततो यदि यत्र क्व वा भद्रम् अभूतमुष्य किं को वार्थ आप्तो भजतां स्वधर्मतः। तस्यैव हेतु प्रयतेत कोविदो न लभ्यते यद्भ्रमताम् उपर्यदः तल्लभे दुःखवदन्यतः सुखं कालेन सर्वत्र गभीरनमहसा। न वै जनो जातु कथञ्चन व्रजेन्मुकुन्द सेव्यन्यवत् अङ्गसंसृतिं स्मरन् मुकुन्दाङ्घ्रि पगूहनं पुनः विहातुमिच्छेन्न रसग्रहो जनः। इदं हि विश्वं भगवान् वेतरो यतो जगत्स्थाननिरोधसम्भवाः तद्धि स्वयं वेद भवान् स्थापिते ते प्रादेशमात्रं भवतः प्रदर्शितं। त्वम् आत्मनात्मानम् अवेह्यमोघदृक् परस्य पुंस परमात्मनः कलाम् अजं प्रजातं जगतः शिवाय तन् महानुभावाभ्युदयोऽधिगण्यताम्। इदं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनम्। अहं पुरातीत भवं मुने दास्यासु कस्याश्च न वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषि निर्विवक्षताम्। ते मय्यपेताखिल चापलेर्भके दान्ते धृतक्रीडनके नुवर्तिनि चक्रुकृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाने मुन्योल्पभाषिनि। उच्छिष्टलेपान् अनुमोदितो द्विजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः। एवं प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचि प्रजायते। तत्रानुभवं कृष्णकथा प्रगायताम् अनुग्रहेणाश्रणवं मनोहराः ता श्रद्धयानुमेनुपदं विशृण्वतः प्रियश्रवस्यङ्गममा भवतरुचिः। तस्मिन् सदा लब्धरुचिर्महामते प्रियश्रवस्य स्खलितामतिर्मम याहमेतत् सदसत्स्वमाया पश्य मयि ब्रह्मणि कल्पितं परे। इत्थं शरत्प्रावृषिकावृतु हरेर्विशृण्वतो मेनुसमं यशोमलं सङ्कीर्त्यमानं मुनिभिर्महात्मभिः भक्तिप्रवृत्तात्मरजस्तमोपः। तस्यैव मेनुरक्तस्य प्रश्रितस्य हतैन सह श्रद्धानस्य बालसिद्धान्तस्य अनुचरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः। येनैवाहं भगवतो वासुदेवस्य वेदसः मायानुभावम् अविदं येन गच्छन्ति तत्पदम्। एतत् संसूचितं ब्रह्मन् स्थापत्रयचिकित्सितं यदीश्वरे भगवती कर्म ब्रह्मणि भावितम्। आमयो यस्य भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम्। एवं नृणां क्रियायो
योगा सर्वे संसृतिहेतवः त एवातुं विनाशाय कल्पन्ते कल्पिता परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितं कुर्वाणा यत्र कर्माणि भगवच्छिक्षया सकृत गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च ॐ नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिमववर्तिकं यदते यज्ञपुरुषं स सम्यक् दर्शनपुमान् इमं स्वनिगं ब्रह्म न वेद्यं मदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वम् अप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदां बुभुत्सितं प्राक्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाणम् उशन्ति नान्यथा त्वमपि अदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदां बुभुत्सितं प्राक्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाणम् उशन्ति नान्यथा हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पञ्चमोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु।